నారాయణీయం దశకం 27 దుర్వాసాసురవనితాప్త దివ్యమాల్యం శక్రాయ స్వయముపదాయ తత్ర భూయః నాగేంద్ర ప్రతివృదితే శాపశక్రం కాక్షాంతి స్వదితర దేవతాం సజానాం శాపేన ప్రదిత జరేధ నిర్జరేంద్రే देवेष्वप्यसुरजितेषु निष्प्रभेषु सर्वाद्याः कमलजपे जमेत्य सर्वदेवा निर्वाणप्रभव समं भवन्तमापुः ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरः परेण दाम्ना हे देवादितिर्जकुलैर्विधाय सन्धिं पीयूषं परिमततेति पर्यसास्त्वम् संधानं कृतवती दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सत्यस्त्वं विनिहितवान् पयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पादोधौ विनिहित सर्वबीजजाले प्रारब्धे मतनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् क्षुब्धाब्धौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यदिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठां वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोदेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेथा उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुर्दृढमिह सम्मदेन सर्वे आविश्वद्वितय गणेऽपि सर्पराजे वैवस्यं परिसमयन्न विदृस्तान् उद्दाम भ्रमण जवोन्नमद्गिरीन्द्रन् यस्तेकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिसादयः प्रमोदात् उद्भ्रान्तानुनुवुरुपात्तपुष्पवर्षाः दैत्योघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहः पावर्षन्नमरगरान्न गणान्न दैत्यसङ्घान् उद्भ्राम्य बहुति मिनक्रचक्रवाले तत्राब्धौ चरमति तेऽपि निर्विकारे एकस्त्वं करयुगकृष्णसर्पराजः सम्राजन् पवनपुरे स पाहि रोगात्।